मम नाम इंदुप्रिया सेन अस्ति। अहं श्री भगवान दास आदर्श संस्कृत महाविद्यालये पठामि। अहं शास्त्री द्वितीयवर्षे षष्ठसत्रार्धे पठामि। अधुना अहम् अनुदित संस्कृतसाहित्यस्य परम्परायाः विषये किञ्चित् चर्चां करितुम् इच्छामि। अथ अनुदित संस्कृतसाहित्यस्य उद्भवः। यदा सम्पूर्णः संसारः सुप्तः आसीत् तदापि भारतीयसाहित्यं स्वमहिम्ना महिमान्वितम् आसीत्। वैदिककालात् आरभ्य संस्कृतसाहित्यं सुसमृद्धम् अस्ति। चतुर्भिः वेदैः तत्पोषकैः षड्भिः वेदाङ्गैः सह इतिहास पुराण मीमांसा न्याय धर्मशास्त्राणि संयोज्य 14 विद्यास्थानानि सुप्रतिष्ठितानि आसन्। उपनिषत्सु 18 विद्या प्रकीर्तिताः। राजशेखरेणपि काव्यमीमांसायां द्वितीयाध्याये एतत् विस्तरशः विचारितवान्। एतेषां विद्यास्थानानां मूलं निखिलवाङ्मयं मूलभूतं वैदिकसाहित्यमेव। देवस्य काव्यं न केवलं काव्यशास्त्रस्य अपि तु अन्येषां शास्त्राणामपि मूलं वर्तते। एतरे महिदासस्य मते समस्तमेव जगत् ईश्वरेण कृतं रूपं, तस्य प्रतिरूपं मनुष्यैः क्रियते। ऋग्वेदे इन्द्रस्य कृते ऋषेण उक्तं रूपं रूपं प्रतिरूपो बभूव तदस्य रूपं प्रतिचक्षणाय इन्द्रो मायाभिः पुरुरूप ईयते युक्ता यस्य हरयः शतादश। तथा च रूपं रूपं माधवा बोहवीति माया कृण्वांस्तन्वं परिस्वं त्रियर्दिवः परिमुहूर्तमागात् स्वयंमन्त्रेण ऋतुपा ऋतावा। अत्र इन्द्रः रूपस्य समानान्तरं प्रतिरूपं रचयति इत्युक्तं। प्रतिरूपरचनायां चापेक्षते शिल्पनिर्माणचातुरी। अत एव प्रतिरूपस्य शिल्पस्य च वर्तते अन्योन्याश्रयसम्बन्धः। शतपथे उक्तमेव यद्वे प्रतिरूपं तच्छिल्पम्। भुवनस्य निर्माता ईश्वरः रूपं निर्माय प्रतिरूपं रचयति। कविरपि विश्वस्य भुवनस्य वा यद्रूपं विलोकयति तदनुसृत्य स काव्ये तत्प्रतिरूपं विचरति। अतश्चोक्तं यो धर्ता भुवनानां च उष्णानां पित्या वेदनामानि गुह्य स कविः काव्या पुरुरूपं दौरिव पुष्यति नभन्तामन्यके समे। यस्मिन् विश्वानि काव्यचक्रे नाभिरिव श्रिता त्रितं जूनि सर्पयत् व्रजे गावो न संयोजे युजे अश्वानवुक्षत नभन्तामन्यके समे। प्रतिरूपनिर्माणे अनुवादप्रक्रिया विनियुज्यते इति वर्तते। प्रतिरूपस्य अनुवादस्य च साम्यं तथैव तिष्ठति च भेदोऽप्यनयोर्मध्ये। अनुवादो मूलस्य प्रतिरूपं प्रतिकीर्ति वा भवति, कच्चिच्चान्यथापि भवति। तथैव प्रतिरूपं कच्चित् रूपम् अनुवदति, कच्चित् अन्नानुवदति। मानवानां चतुष्षष्टिकलात्मकं समस्तशिल्पम् अनुवादात्मकमेव वर्तते। वैदिकः ऋषिः महिदासः तस्य एतरे ब्राह्मणे समस्तकलाः शिल्पानि वा द्विधा स्वीकरोति। तदनुकरणेन मानवः स्वशिल्पं कलां कवितां वा रचयति। तदत्र अनुकृतिः कथ्यते। एतेषां देवशिल्पानाम् अनुकृतिः शिल्पमधिगम्यते। हस्ती कंसो वासो हिरण्यम् अश्वत्री रथः शुक्रनीतो 32 विद्याः परिकीर्तिताः। चतुष्षष्टिकलाः अन्या इमाश्च 32 विद्या अन्या इत्यपि शुक्रेण व्याख्यातम्। विद्याहीनास्तु कला संख्यातुं नैव शक्यते। विद्यामुख्यास्तु 32 चतुष्षष्टिकलाः स्मृताः। यद्यत् स्यात् वाचिकं सम्यक् कर्म विद्याभिसंगितम् शक्ताङ्मुखोऽपि तत् कर्तुं कलासंज्ञं तु तत् स्मृतं। विद्यानां कलानां च नामानि तु पृथक् पृथक्। ऋग्यजुः साम च अथर्ववेदा आयुर्धनुक्रमात्। गान्धर्वश्चैव तन्त्राणि उपवेदाः प्रकीर्तिताः। शिक्षा व्याकरणं कल्पो निरुक्तं ज्योतिषं तथा। छन्दः षडङ्गानि मानि वेदानां कीर्तितानि हि।
मीमांसात् अकर्षसंख्यानि वेदान्तो योग एव च इतिहासः पुराणानि स्मृतयो नास्तिकं मतम् अर्थशास्त्रं कामशास्त्रं तथा शिल्पम् अलङ्कृतिः काव्यानि देशभाषा अवसरोक्ति यावनं मतं देशादिधर्मा द्वात्रिंशदेता विद्याभिसंहिताः शुकस्य अस्मिन् विद्याविमर्शे अर्थशास्त्रं कामशास्त्रं शिल्पशास्त्रम् अलङ्कृतिकाव्यानि वेशभाषा अवसरोक्ति यावनं मतं देशादिधर्मा इति नवनवाः विद्या निरूपिता कथमत्रापि अनुवादस्य परिगणनं न जातमति चेत् नेति आचार्य राधावल्लभ त्रिपाठिना द्वात्रिंशद् विद्यासु देशभाषाज्ञानमिति 29तमा विद्या शुक्रेण उक्ता विभिन्नानां देशानां भाषासु प्रावीण्येनैव देशभाषाज्ञानम् अनुवादकेन अनुवाद्यमानग्रन्थस्य भाषा अवश्यं ज्ञेया अस्या च भाषायां स ग्रन्थो अनुवाद्य स्वात्वावश्यं तस्य विज्ञाता स्यादेव अतएव विद्यासु परिगणितस्य देशभाषाज्ञानस्यैव काचन परिणतिरस्ति अनुवादविद्येति वक्तुं युज्यते विद्याया अभिव्यक्तिः कर्मणि परिणतिर्वा कलेतुच्यते कश्चन जनु अनुवादस्य शास्त्रं जानाति अनुवादविद्यां विवेचयितुं शक्नोति स एव यदा अनुवादकर्मणि प्रवृत्तस्तत्र पाठवं प्रकृतिकरोति तदा तदीयं कर्म कला जायते विद्यायां भवति ज्ञानं कलायां तस्यैव ज्ञानस्य व्यवहारे प्रतिफलनं कलाकारस्यात्मतृप्तिः रसिकस्य सौन्दर्यानुभूतिर्वेति अन्यो विवेकः ज्ञानदृष्ट्या अनुवादो नाम विद्या परिणतिदृष्ट्या च स एव कलेति वक्तुं शक्यते यद्यपि पाश्चात्यमतेन भाषान्तरमात्रम् अनुवादेन बोध्यते तथापि वेदकालाद्यविधि संस्कृतपरम्परायाम् अनुवादस्य काचिदु भव्यपरम्परा वर्तते तदर्थं रूपप्रतिरूपे बिम्बप्रतिबिम्बो आभास इत्यादि शब्दाः प्रयुक्ता शास्त्राणां भाष्य समीक्षा चूर्णिका वार्तिक टीका पंचिका संग्रहादिषु प्रमुखतः अनुवाद प्रक्रिया एव वर्तते कालिदासेन तु शुकस्य अनुकरणम् अपि अनुवादरूपेण स्वीकरोति ध्वनिकारः आनन्दवर्धनः टीकाकारः अभिनवगुप्तस्तु वाक्यार्थस्य विविधनिरूपणप्रकारम् अनुवादरूपेण निरूपयतः अनुवादशब्दः अधुना यस्मिन् अर्थे प्रयुक्तः भवति संस्कृतपरम्परायां तु सर्वथा स अर्थः न लभ्यते परम्परायां तु मूलकृते अनुवादस्य प्रतिरूपं छाया प्रतिबिम्ब आभासश्चेत्यादयः शब्दाः व्यवहृताः दृश्यन्ते